सकलभुवनहेतुम् सत्यधर्मानुकूलम् श्रितजनकुलपालम् धर्मशास्तारमीडे। हरिहरसुतमीशम् वीरवर्यम् सुरेशम् कलियुगभवभीतिध्वंसलीलावतारम् जय विजयलक्ष्मी सुसंश्रुताजानुबाहुम् मलयगिरिनिवासम् धर्मशास्तारमीडे। वरशिवमयमीड्यम् भूतनाथम् मुनीन्द्रम् करधृतविकचाब्जम् ब्रह्मपञ्चस्वरूपम् मणिमयसुकिरीटम् मल्लिकापुष्पहारम् वरवितरणशीलम् धर्मशास्तारमीडे। हरिहरमयमाया बिम्बमादित्यकोटि द्विषमलमुखेन्दुम् सत्यसन्तम् वरेण्यम् उपनिषदविभाव्यम् ओमिति ध्यानगम्यम् मुनिजनहृदि चिन्त्यम् धर्मशास्तारमीडे। कनकमयदुकूलम् चन्दनाद्रावसि।